श्रीयाञ्जनेयं प्रसन्नाञ्जनेयं प्रभादिव्यकायं प्रकीर्तिप्रदायम् भजे वायुपुत्रं भजे बालगात्रं भजे हंसरूपं भजे शक्तिरूपम् अंजनागर्भासम्भूतं केसरी नन्दनं शुभं वायुपुत्रं महावीरं रामदूतं नमाम्यहं सुग्रीवमित्रं परमोपकारं रामानुकूलं रणधीरवीरं लङ्कापुरी दहनकारं सीताशोकविनाशनम् अशोकवनिका मध्यस्थं सीतादेवी समाश्वासम् रामदूतं महावीरं हनुमन्तं नमाम्यहम् रामेश्वर सन्देशहारं लक्ष्मण प्राणदायकं द्रोणगिरिशिखराहारं भक्तानामभयप्रदम् विद्यावान् गुणवान् वीरः धीरः शौर्यपराक्रमः रामकाजकरे बेको आतुरो हनुमान् कपिः बुद्धिर्बलं यशोधैर्यं निर्भयत्वं आरोगता अजाड्यं वाक्कटुत्वं च हनुमत्स्मरणात् भवेत् कञ्चनाद्रिकमनीय विग्रहं पारिजात तरुमूलवासिनं भावयामि पावनात्मजं रामदूतं महाबलम् यत्र रघुनाथ कीर्तन वक्त्रतकरुतमस्तकाञ्जलि बाष्पवारी परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा